श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ त्रयोदशोऽध्यायः 13வது அத்தியாயம் விதுரரின் அறிவுரையின்படி திருதராஷ்டிரர் வனம் செல்லுதல். சூத உவாச்ச விதுரஸ்தீர்த்தயாத்ராயாं மைத்ரேயாதாத்மனோ கதிம் ஞாத்வா காதாஸ்தினபுரம் தயா வாப்த விவித்சிதः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्वैवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौगं विरहौत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासनपरिग्रहम् तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राहत्तेषां च शृण्वतां युधिष्ठिर उवाच अपि स्मरथनो युष्मत्पक्षश्चायासमेधितान् विबद्गणाद्विषाज्ञातेर्मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वश्चरद्भिक्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृथा अपि न सुहृदस्तात बान्धवा कृष्णदेवताः दृष्टा श्रुता वा यदव स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डं यतावद् अघकारिषु यावद्दधारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्दोर्जीविताशायया भवान् भीमापवर्जितं पिण्डं आधत्ते गृहपालवत् अग्निर्सृष्टो दत्तश्च गरोदाराश्च दूषिताः
ऋतं क्षेत्रं धनं येषां तद्धत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिश्चथो जीर्णो जरया वाससीव गतस्वार्थम् इमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यस्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचिं दिशं यातो स्वैरज्ञातगतिर्भवान् हितोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान्नत्वातिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणेक्वनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्था पितृ व्यह्वगतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुः स भार्यया आशं समानशमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वानः सुहृदशिशून् अरक्षतां व्यसनतः पितृव्यौ क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षानो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभोः पादावनुस्मरन् सञ्जय उवाच नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेदगतिं पित्रो भगवन् क्व गतावितः अम्बा वाहतपुत्रार्था क्व गता च तपस्विनी कर्णधारैवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तमः नारद उवाच मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपाला यस्ये मे वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धा स्वधामभिः वाग्दन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुस्यातां तथैवेशेच्छया नृणां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहाधन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाताः कृपणा वर्तेरंस्ते च मां विना
कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनं तदितं भगवान् राजन् एक आत्मात्मनां स्वदृक् अन्तरो अनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपो अवतीर्णोऽस्याम् अभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद् यूयमवेक्षध्वं भवेत् यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीन् यथाविधि अभक्षौपशान्तात्मा स आस्ते विगदैशनः जितासनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्तरजसत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे कढाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्गो निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयिवाभुः संन्यस्ताखिलकर्मणः स वा अद्यतनात् राजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थिता पतिं साध्वी तमग्निम् अनुवेक्ष्यति विधुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्धातीर्थनिषेवकः इत्युक्त्वाथारुहत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुषः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोऽध्यायः। हरे नमः हरे नमः हरे नमः।